महादेवे नमः अस्य श्रीलिदादिव्यसहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवदारषय अनुष्टुप्छन्द परमेश्वरी देवदा श्रीमद्वाग्भवकूडेदिबीजं मध्यकूडेदिशक्ति शक्तिकूडेदि कीलकं मूलप्रकृतिहृदि ध्यानम् ॐ सिन्दूरारुणविग्रहां तृणयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मिदमुखी क्षूरुहा पाणिभ्यामलिपूर्णरत्नचषं रक्तोत्फलं बिभ्रदीं सौम्यां रक्तखस्तरक्तचरणां ध्यायेद् परामम्बिगां ध्यायेद परामं पद्मासनस्तां विकसितवदनां पद्मपत्रादयाक्षिं हेमाभां पीतवस्त्रां करकलिदलसत् हे वराङ्गीं सर्वालङ्गारयुक्तां सददमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुदां सर्वसम्वत्प्रदात्रीं सकुङ्गुमविलेपनां अळिकचुम्बिकस्तूरिकां समन्दहसिदेक्षणां देक्षणां अशेषजनमोहिनी अरुणमाल्यभूषाम्बरां जबाकुसुमभासुरां जबविधौ स्मरेदम्बिकाम् अरुणां करुणादरङ्किताक्षिं धृतपाशाङ्गुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानी ॐ श्रीमहादेव्यै नमः ॐ श्रीमादा श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुत्थ्यदा उथ्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्य क्रोधाकाराङ्गुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्च तन्मात्र चम्बकाशोगपुन्नागसौगन्धिकलसत्कच गुरुविन्दमणिश्रेणीकनत्कोडीरमण्डिता अष्टमीचन्द्रविभ्राजदलिगस्तलशोभि मुखचन्द्रकळङ्गाभमृगनाभिविशेषगा वदनस्मरमाङ्गल्या गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाह चलन्मीनाभलोजना नवजम्बकपुष्पाभनासादिण्डविराजिदा तारागान्धितिरस्कारि नासाभरणभासुरा कदम्बमञ्जरी क्लिप्तकर्णपूरमनोहरा ताडङ्कयुगलीभूततबनोडुपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यकारीरदनच्छदा शुद्धविद्याङ्गुराकारद्विजपङ्क्तिद्वयोज्ज्वल कर्पूरवीडिकामोदः समागर्षधिगन्धरा निजसल्लापमातुर्यनिर्भत्सित मन्दस्मितप्रभापूरमज्जत्कामेशमानसा अनाकलितसादृश्यच्चुभुगश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्दरा कनगाङ्कदकेयूरकमनीयभुजान्विदा यत्नग्रैवेयचिन्दाकलोलमुक्ताफलान्विदा का कामेश्वरप्रेम रत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमाली लिताफलकुचद्वयी लक्ष्यरोमलदाधारदासमुनेय मध्यमा स्तनभारदळन्मध्यपट्टबिन्दवलित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कडीतडी धी। रत्नकिङ्गिणि कामेशज्ञादसौभाग्यमार्धवोरुद्वयान्विदा माणिक्यमकुडाकारज्जानुद्वयविराचित इन्द्रगोपपरिक्षिप्त स्मरतूणाभजङ्गिका गूढगुल्फा कूर्मपृष्ठजिष्णुप्रपदान्विदा न पदद्वयप्रभाजालपराकृतसरोरुहा शिञ्जानमणिमञ्जीरमण्डित श्रीपदाम्बुजा मराळीमन्दगमनामहालावण्यशेवतीः सर्वारुणानवध्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्गस्थ शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्ता श्रीमन्नगरनायिका चिन्दामणिगृहान्तस्तः पञ्चब्रह्मासनस्थिदा महापद्माडवीसंस्था कदम्बवनवासिनी सुधा सागरमध्यस्त कामाक्षी का देवः श्रीगणसङ्गादस्तूयमानात्मवैभवा फण्डासुरवधोद्युक्तः ಸಂವತ್ಕರೀಂ ಸೂ ಸಿರವ್ರಜ ಸೇವಿತ ಅಶ್ವಾರೂಢಾಷ್ಟಾದಶ್ವಕೋಿ ಕೋಟಿರಾವೃತ ಚಕ್ರಜರಥಾರೂಢ ಸರ್ವಾಧ ಪರಿಷತ ಗೇಯಚಕ್ರರಧಾರೂಢಮಣೀ ಪರಿ ಸೇವಿತ ಕಿರಿಚಕ್ರರಧಾರೂಢನಾಥ ಪುರಸ್ಕೃತ ಜ್ವಾಲ ಮಾಲಿನ ವಗ್ನಿ ಪ್ರಾಕಾರ ಮಧ್ಯಗಾ ൈന്യവോദ്യുക്തശക്തിവിക്മഹർഷ്യ പരാക്രമാണോപനിരീക്ഷണ സമുത്സുഖമഹാദീ നമ